तर्हि अत्र अस्य को अर्थः? उपचारः। वयं कस्य परिभाषां लिखितवन्तः? उपचारो हि नाम, उपचारो हि नाम अत्यंत विषकलितयोः पदार्थयोः सादृश्यातिशयमहिम्ना भेदप्रतीति स्थगनमात्रम्। अर्थं वदतु, भवती जानाति? अत्यंत दो पदार्थों का अत्यंत सादृश्य होता है। अत्यंत विषकलितयोः पदार्थयोः इत्यस्य को अर्थः? अत्र आगच्छतु। हरि ओम्, अत्र आगच्छतु। दो अलग-अलग भिन्न पदार्थ तत्र भेदप्रतीतेः स्थगनं जायते। इत्युक्तौ किं? द्वौ पदार्थौ तादृशौ स्तः यत्र महान् भेदः वर्तते, अभेदः नास्ति। तर्हि अत्यन्तयोः भिन्नपदार्थयोः पूर्णतः तौ पदार्थौ भिन्नौ स्तः चेदपि तत्र तयोर्मध्ये भेदस्य प्रतीतिः यदि न जायते, ईदृशं प्रयोगं वयं कुर्मः चेत् तत्र किं वदामः? अत्र उपचारः, उपचारपद्धत्या प्रयोगः। यथा उदाहरणं ददामि एकम्। अग्निर्माणवकः, अग्निर्माणवकः अथवा गौर्वाहिकः। अत्र पश्यतु, अग्निः भिन्नपदार्थः, माणवकश्च भिन्नपदार्थः। द्वितीय उदाहरणे गौः भिन्नपदार्थः, वाहिकः कश्चन मनुष्यः, सः भिन्नः एव। किन्तु यदा वयं वदामः अग्निर्माणवकः इत्युक्तौ किं वक्तुम् इच्छामः? तत्र माणवकः नाम कश्चन बालकः वर्तते, तस्य विषये वयम् एवं विशेषणं दद्मः, अग्निर्माणवकः। किमर्थम् एवं वदामः? यादृशं तेजः अग्नौ वर्तते तादृशं तस्मिन् माणवके वयं पश्यामः। अतः तत्र उपचारवृत्त्या किं वदामः? अग्निर्माणवकः। कश्चन वीरपुरुषः वर्तते, वीरबालकः वर्तते, तर्हि तत्र तस्य वीरतायाः अतिशयं बोधयितुं वयम् ईदृशं प्रयोगं कुर्मः। द्वितीय उदाहरणे यः गौपदार्थः वर्तते, तस्मिन् यत् जाड्यं मान्द्यं यत्किमपि वर्तते तादृशं कस्मिंश्चित् पुरुषे वयं पश्यामः। तर्हि तत्र एवं प्रयोगं कुर्मः, गौर्वाहिकः। वाहिक देश का जो वासी है वो बैल है, ऐसे बोलते है ना। तो अभी वो बैल तो अलग होता है ना, बैल तो 4 पैरों वाला होता है, उसका काम अलग है, वो पशुत्व को धारण करता है। और वाहिक तो कोई पुरुष है, वो तो भिन्न है। तो दोनों भिन्न पदार्थ हैं कि नहीं? लेकिन दोनों भिन्न पदार्थों में भी हम इस तरह के प्रयोग से क्या दिखाना चाह रहे हैं? अभिन्नता दिखा रहे हैं। उनमें जो भेद था उस प्रतीति का स्थगन हो गया, अब वो भेद नहीं दिखाई दे रहा है। क्यों? क्योंकि जो जाड्य मान्य आदि गुण थे उनका आरोप हमने किस पे कर दिया? वाहिक पर। और वैसे ही प्रथम उदाहरण में अग्नि में जो तेज है, जो पवित्रता है, उसका आरोप हमने माणवक पे कर दिया, बालक पे कर दिया। अयमेव भवति उपचारः, इयमेव लक्षणा अथवा भक्तिः। इदानीं भक्तेः इतोपि किञ्चित् विवरणं करोति। मुख्यार्थस्य भङ्गः भक्तिः, एतदपि भवद्भिः ज्ञातव्यं। मुख्यार्थस्य भङ्गः भक्तिः। तर्हि अत्र पश्यन्तु, उदाहरणेषु भवति वा मुख्यार्थस्य बाधः, मुख्यार्थस्य भङ्गः, भक्तिः। भज्यते अनेन मुख्यार्थः, मुख्यार्थः बाध्यते। मुख्यार्थः अत्र भिन्नः भवति, लक्ष्यार्थः भिन्नः भवति। तर्हि ईदृशं यदा स्थलं भवति तत्र किम् उच्यते? यत्र मुख्यार्थे बाधा उत्पद्यते तत्र भक्तेः स्थलं, भक्तेः वा लक्षणायाः। तर्हि अत्र मुख्यार्थे बाधा भवति न वा? अग्निपदार्थः एव माणवकपदार्थः तु न भवितुं शक्नोति। तर्हि मुख्यार्थे बाधा अवश्यम् उत्पद्यते। तथैव
यः गौपदार्थः सः वाहिकपदार्थः भवितुं न शक्नोति, किन्तु तत्र ये गुणाः सन्ति तेषां गुणानाम् आरोपः वयम् अन्यस्मिन् पदार्थे कुर्मः। तस्मात् किं जायते, भिन्नयोः पदार्थयोः अपि अभिन्नत्वमेव दृश्यते, भेदप्रतीतेः स्थगनं तत्र जायते इत्येव कथ्यते उपचारः। तत्र काव्यप्रकाशे किमुक्तम्, आरोपिता क्रिया लक्षणा। पुनः तत्र लक्षणायाः परिभाषा किमुक्ता, मुख्यार्थपाठे तद्योगे रूढितोऽथ प्रयोजनात् अन्योर्थो लक्ष्यते यत् सा लक्षणा आरोपिता क्रिया, सा न मुख्या वृत्ति, सा आरोपिता क्रिया वर्तते। मुख्या वृत्ति का भवति इति कदाचित् यः भवद्भिः ज्ञातं स्यात्, तत्र संकेतग्रहस्य विषये यत् पठितं स्यात् तत्र भवद्भिः ज्ञातं स्यात्, तत्र मुख्या वृत्ति भवति, अभिधा वृत्ति भवति, यत्र मुख्यार्थस्यैव ग्रहणं भवति, संकेतितार्थः ज्ञायते। अत्र तु उच्यते एव सः न मुख्योऽर्थः, सः तु आरोपितः अर्थः, अमुख्यो अर्थः भवति। तर्हि एतावत् जातम्। अनन्तरं भक्तिशब्दस्य अर्थं भवन्तः ज्ञातवन्तः, उपचारशब्दस्य अर्थं ज्ञातवन्तः। इदानीं भाक्तः, भाक्तवादिनः इति कथ्यते न, तर्हि भक्तेः आगतः भाक्तः, भक्तेः अथवा गुणवृत्तेः आगतः यः अर्थः सः गौण अर्थः, लाक्षणिकः अर्थः अथवा भाक्तः। ज्ञातं, भक्तेः आगतः, तत्र सूत्रं वर्तते न, ततः आगतः इति। तर्हि भक्तेः आगतः, जो हमें भक्ति से प्राप्त हुआ है, भक्ति का मतलब ईश्वर की भक्ति नहीं, यहाँ भक्ति से जो प्राप्त हुआ है, इस प्रक्रिया से जो हमें प्राप्त हो रहा है अर्थ, वो अर्थ क्या कहलाता है, भाक्त कहलाता है। ज्ञातं, भक्तेः आगतः भाक्तः इति। एतावत् इदानीं स्पष्टं स्यात्, भक्तिः किं, भाक्तः इत्युक्तौ लाक्षणिकोऽर्थः अथवा अमुख्योऽर्थः, एते सर्वेपि पर्यायाः एव। उपचारः कीदृशः भवति इति परिभाषामपि वयं ज्ञातवन्तः। अधुना अग्रे पश्यामः किमुच्यते। अत्र एकमितोपि ज्ञातव्यं यत् लोचनकारेण उच्यते, अभिधेयेन सामीप्यात् सारूप्यात् समवायतः वैपरीत्यात् क्रियायोगा लक्षणा पंचधा मता। लोचनकारेण लक्षणायाः पञ्चप्रकाराः अत्र प्रोक्ताः। के ते पञ्चप्रकाराः? तर्हि उक्तम्, अभिधेयेन सामीप्यसम्बन्धात् एकः प्रकारः, द्वितीयः सारूप्यसम्बन्धात्, तृतीयः समवायसम्बन्धात्, चतुर्थः वैपरीत्यात्, पंचमश्च क्रियायोगात्। ये लक्षणा के 5 भेद बोले हैं। समझ में आ रहा है बेटा? लेखनीयमस्ति, अत्र अस्ति लोचनटीकायाम्। अस्तु, ग्रन्थः नास्ति, तर्हि लिखामि, एतत् ममापि स्मरणे तु नास्ति। एते 5 प्रकाराः उक्ताः। अभिधेयेन सामीप्यात्, सारूप्यात्, समवायतः, वैपरीत्यात्, क्रियायोगात् लक्षणा पंचधा मता। अत्र सर्वेषाम् उदाहरणानि तु न ददामि, एकस्य एव उदाहरणं ददामि, यतोहि तत् भवन्तः जानन्ति। एवं लक्षणा पञ्चविधा भवितुं शक्यते। यथा अभिधेयेन सामीप्यसम्बन्धः क्व भवति इत्यस्य प्रसिद्धम् उदाहरणं भवन्तः जानन्ति। कुत्र? गङ्गायां घोषः इत्यत्र। अत्र गङ्गापदस्य मुख्योऽर्थः भिन्नः। कः सः अर्थः? विशिष्टजलप्रवाहः। तत्र सप्तमे विभक्तेः प्रयोगः कृतः वर्तते। तर्हि गङ्गायां तु अधिकरणत्वं न सम्भवति, तत् मुख्यार्थे बाधा जायते। गङ्गायां घोषाणां स्थितिः न सम्भाव्यते। अतः मुख्यार्थे बाधा यदा भवति तदानीं
सामीप्य सम्बन्धात् कः अर्थः उपस्थितः भवति? तटरूप अर्थः उपस्थितः भवति। सः अर्थः लाक्षणिकः अर्थः भवति। तर्हि गङ्गापदं तटार्थे लाक्षणिकः इति उच्यते। तर्हि ईदृशं सर्वेषाम् उदाहरणानि भवन्ति। क्वचित् सारूप्यस्य, यथा इदानीम् अस्माभिः दृष्टम् अग्निर्माणवकः गौरवाहिकः इति, तर्हि इत्थम् उदाहरणानि भवद्भिः द्रष्टव्यानि। तर्हि इदानीम् अस्माभिः वस्तुतः भाक्तवादीनां खण्डनं पठनीयमस्ति। एतावत् मया एतदर्थं बोधितं यतोहि भक्तिः किं, भाक्तः किं, तत्र अमुख्यः अर्थः कः, एतत् सर्वम् अस्माभिः ज्ञातव्यं। पुनः उपचारः कः, यतोहि तस्मिन् विषये एव इदानीम् अग्रे चर्चा भविष्यति। एतावत् ज्ञातं? अत्र एका जिज्ञासा अस्ति। हा। यत्र उपचार विषये वयं चर्चां कृतवन्तः, अत्र अग्निर्माणवकः गौरवाहिकः, अत्र वयं आरोपं कुर्मः साक्षात् चेत् रूपकालङ्कारः यत्र भवति तत्रापि उपचार इति माध्यमेन कथयितुं शक्नुमः। तर्हि एवं भवत्येव। अत एव अलङ्कारध्वनेः तत्र भेदरूपेण ग्रहणं कृतं वर्तते। नो चेत् ईदृशानि बहूनि स्थलानि भवन्ति यत्र तत्र वयं लक्षणावृत्त्या अपि अर्थं बोधयितुं शक्नुमः, किन्तु तत्र अलङ्कारः अपि कश्चन दृश्यते। अतः बहुत्र ईदृशानि उदाहरणानि भवन्ति। अतः वस्तुध्वनिमेव केवलं स्वीकुर्मः चेदपि कार्यं न प्रचलति। अथवा ये केचन वदन्ति यथा विश्वनाथः रसध्वनिमेव स्वीकुर्वन्तु, तदपि न चलति। यतोहि क्वचित् किं भवति, अलङ्काराणां वैचित्र्यं तु दृश्यते, किन्तु तत्र एवं प्रतीयमानः कश्चन अद्भुतः अर्थः तु न दृश्यते। चेत् तत्र रसध्वनेः यदि अनुपस्थितिः अस्ति चेदपि अलङ्कारवशात् तत्र किमपि भिन्नार्थं तु वयं ज्ञातुं प्रभवामः। अतः तत्र अलङ्कारध्वनेः अपि सत्ता स्वीकरणीया एव भवति। तर्हि एवं बहुत्र भवति। तत्र रूपकालङ्कारस्य क्वचित् भवान् इत्युक्ते एतदेव भवति साङ्कर्यं, यत्र वयं अनेन विधिना अपि वक्तुं शक्नुमः, द्वितीयप्रकारेण अपि तत्र वक्तुम् अर्हामः। अत्र किमर्थम् अर्थे वैचित्र्यमस्ति। कदाचित् अलङ्कारमुखेन, कदाचित् विषयवस्तुना, कदाचित् तत्र प्रतीयमानः अर्थः भवति। इत्युक्ते नास्ति कश्चन अलङ्कारः चेदपि तत्र रसस्य प्रतीतिः जायते, अनुभूतिः जायते। तर्हि ईदृशानि स्थलानि भवन्ति। अग्रे अत्र किं कथ्यते इति पश्यामश्चेत् भाक्तः इति भवद्भिः ज्ञातं। इदानीम् अत्र काव्यप्रकाशस्य या कारिका वर्तते सापि उक्ता मया। मुख्यार्थपादः, मुख्यार्थयोगः, रूढिः अथवा प्रयोजनम्, एते त्रयः यत्र भवन्ति तत्र लक्षणायाः बीजं भवति। एतत् लक्षणायाः बीजं किं? तर्हि तत्र एतेषां त्रयाणाम् उपस्थितिः अपेक्षते इति अत्र लोचनकारेण उच्यते अपि। एतेषां इत्युक्ते त्रयसद्भाव उपचारबीजम् इति उच्यते। उपचारबीजमपि तदेव। तर्हि उपचारपदस्य अर्थः भवद्भिः सम्यक्तया ज्ञातव्यः। एतावत् उक्तं, तदुत्तरम् अग्रे चलामः। यत्र खण्डनं प्रस्तुतं किमुच्यते? प्रथमोद्योते यदा अभाववादीनां खण्डनं समाप्तं भवति, तदुत्तरं भाक्तवादीनां खण्डनं प्रस्तौति आनन्दवर्धनः। उच्यते यदप्युक्तं भक्तिर्ध्वनिरिति तत् प्रति समाधीयते। यदुक्तमस्ति भक्तिः ध्वनिः, एते किं वदन्ति भाक्तवादिनः? यत् ध्वनेः पृथक्तः सत्ता नाङ्गीकरणीया। इत्युक्ते प्रथमे एव ते एतत् प्रतिपादयन्ति यत् ध्वनिः अस्ति। ते न ध्वनिः नास्ति इति न कथयन्ति। ध्वनिः अस्ति, किन्तु तस्य पृथक्तः सत्ता नाङ्गीकरणीया। भक्तिः ध्वनिः, भक्तिरेव ध्वनिः वर्तते इति। इदानीम् एतदेव एतत् अस्ति इति वयं कदा वक्तुं प्रभवामः? तत्रापि संभावना त्रयं वर्तते। काः ताः संभावना इति पश्यामः। हम जो बोलते हैं ना कि ये यही है, हम बोल रहे हैं लक्षणा ही व्यंजना है, तो क्यों है ऐसा?
इसके पीछे क्या क्या हेतु हो सकते हैं, तो वो भी हम देखते हैं। 3 प्रकार से हम इस तरह की बात कह पाते हैं। कब? तो एक तो पर्याय हो, या वो उसका लक्षण बन जाए, या उपलक्षण बन जाए। तर्हि किम उच्यते अत्र? त्रयाणामपि खण्डनं क्रमेण करोति आनन्दवर्धनः। भक्तिः ध्वनेः पर्यायः इति प्रथमम्। एतत् मुख्यम्, एतदेव ज्ञातव्यमस्ति अस्माभिः। प्रथमं किं? भक्तिः ध्वनेः पर्यायः स्यात् इति प्रथमा शंका। द्वितीया शंका, भक्तिः ध्वनेः लक्षणम्। तृतीया शंका, भक्तिः ध्वनेः उपलक्षणम् इति। तर्हि अस्माभिः ज्ञातव्यं पर्यायः यथा भवति। घटस्य पर्यायः कलशम् इति वयं वक्तुं शक्नुमः। घड़ा और कलश दोनों बोलने से एक ही पदार्थ की उपस्थिति होती है, तो हम उनको क्या बोलते हैं? ये पर्याय है ना। तर्हि इदानीम् आदौ यदा वयं पर्यायत्वेन यत्किमपि वदामः, तत्र मूले किं भवति? स्वरूपभेदे स्वरूपे भेदः न भवति, स्वरूपं तत्र समानं भवति। तदानीं वयं वक्तुं शक्नुमः अयं पदार्थः न वस्तुतः पदमेव तस्य पर्यायः इति। तर्हि यत्र यत्र वयं भक्तिः इति वदामः, तत्र तत्र ध्वनिः इति वदामः। जब पर्याय कोई शब्द होता है तो हम उसको पर्याय के रूप में क्यों प्रयोग कर रहे होते हैं? क्योंकि स्वरूप में कोई भेद नहीं होता है। जैसे कि कोई एक बोलो शब्द जल और नीर या वारी, इनको हम पर्याय बोलते हैं ना। तो एक ही पदार्थ की उपस्थिति हो रही है, तो स्वरूप में कोई भेद नहीं है ना। इसलिए जहां जहां हम जल शब्द का प्रयोग कर रहे हैं, वहां पे नीर भी बोल देंगे तो कोई हानि नहीं होगी, ठीक है ना। तो ऐसी जब स्थिति होती है तब हम बोल सकते हैं कि हाँ, जल ही नीर है। वैसे हम यहाँ बोल सकते हैं क्या? भक्ति ही ध्वनि है। भाक्तवादिना कथयन्ति, हाँ वक्तुं शक्नुवन्ति, पर्यायत्वेन स्वीकुर्वन्तु, किन्तु आनन्दवर्धनः तस्य खण्डनं प्रस्तौति सम्प्रति। द्वितीय स्थितिः का? भक्तिः ध्वनेः लक्षणम्। खण्डनं पश्यामः इदानीं, यत् कथं स्वरूपं भिन्नम् अस्ति। भक्तेः स्वरूपं भिन्नं, ध्वनेः स्वरूपं भिन्नम्। इदानीं द्वितीयं यद् वदति, भक्तिध्वनेः लक्षणं स्यात्। तर्हि लक्षणं कदा भवति? अस्मिन् विषये वयं पठितवन्तः प्राक्। यदि लक्षणं भवति चेत् तत्र असाधारणधर्मवत्ता स्यात्, दूषणत्रय राहित्यं स्यात्, न तु अव्याप्ति दोषः स्यात्, न अव्याप्ति दोषः स्यात्, न असंभव दोषः स्यात्। तर्हि आनन्दवर्धनः तत्र दोषान् दर्शयति। यदि एवं लक्षणं भवद्भिः क्रियते चेत् तत्र अतिव्याप्ति दोषः भवति, अव्याप्ति दोषोऽपि भवति। केचन तत्र असंभव दोषमपि दर्शयन्ति। तर्हि भक्तिः ध्वनेः लक्षणं भवितुं न शक्नोति। द्वितीयस्यापि खण्डनं भवति। कथम् इति क्रमेण उदाहरणमाध्यमेन वयम् इदानीं जानीमः। प्राक् भूमिकां सर्वामपि भूमिकां प्राक् सूचयामः। तृतीयस्थले किमुच्यते? भक्तिः ध्वनेः उपलक्षणम्। उपलक्षणं नाम किं भवति? हाँ, लक्षणस्य समीपम् एतदपि वक्तुं शक्नुमः। इतोपि किञ्चित् स्पष्टता अपेक्षते। उपलक्षणं नाम किं भवति? लक्षणं कतिविधं भवति? सूत्रस्य लक्षणं भवति। सूत्रस्य लक्षणं भवान् वदतु। लक्षणं कतिविधं भवति? गोविंद के पास ये बालक बैठा है ना, क्या नाम है बेटा? अच्छा, भास्कर आ ही गए। धीरज कहाँ है आज? वो भास्कर भी आ गए। आपको मैं भास्कर कह रही थी ना, अभी भास्कर नाम से वो विद्यार्थी उपस्थित हुए। कहाँ से आए? उत्तराखंडात आगतः। उत्तराखंड से आए तो आप उत्तराखंड से आए। हाँ, अस्तु। भास्कर भवान् अवगच्छति?
संस्कृत में बोल रही हूँ तो समझ में आ रहा है, कुछ आ रहा है तो भी ज्यादा समझने की कोशिश करो। कम से कम संस्कृत सुनने का अभ्यास हो जाएगा तो फिर समझ में भी आने लगेगी। तर्हि अत्र लक्षणं कतिविधम् अस्मिन् विषये मम प्रश्नः अस्ति। सामान्यं स्वरूपलक्षणं भवति, द्वितीयं तु तटस्थलक्षणं। स्वरूपलक्षणं भवति, तटस्थलक्षणं भवति। स्वरूपलक्षणं नाम किं भवति? किं भवति? वेदान्तं कोऽपि पठितवान्? न। अस्तु, अन्येषु शास्त्रेषु अपि चर्चा जायते। भवद्भिर्पठितं स्यात्, तत्र नेट् परीक्षायाम् अस्ति तावत् ब्रह्मसूत्रस्य सः भागः। तत्र लक्षणविषयिणी महती चर्चा वर्तते। स्वरूपलक्षणं भवति, तटस्थलक्षणं भवति। तत्र वक्तव्यं बहु अस्ति, इत्युक्ते बहु वक्तुं शक्यते, किन्तु सामान्यरूपेण एव वदामि, यतोहि सः मुख्यः विषयः इदानीं नास्ति। स्वरूपमेव लक्षणं यत्र भवति तत्तु भवति स्वरूपलक्षणं। यथा ब्रह्मणः स्वरूपलक्षणं किम्, अस्मिन् विषये चर्चा जायते। तर्हि सत्यं ज्ञानम् अनन्तं ब्रह्म इति लक्षणं ब्रह्मणः उक्तः। सत्यस्वरूपं, ज्ञानस्वरूपम्, अनन्तस्वरूपं। तर्हि यस्मिन् काले सृष्टिः न भवति, प्रलयकालः भवति, तस्मिन् काले अपि ब्रह्मणि एतानि तत्त्वानि भवन्ति न वा? स सर्वदा सत्यस्वरूपं, ज्ञानस्वरूपं, अनन्तस्वरूपं भवति न वा? भवति। तर्हि तादृशं तस्य लक्षणं किं भवति? स्वरूपलक्षणं। ये बड़ी सामान्य बात है, सबको जाननी चाहिए। किसी भी पदार्थ का ये स्वरूप लक्षण है या तटस्थ लक्षण है ना? तो स्वरूप लक्षण क्या होता है? स्वरूप को ही बता रहा है, स्वरूप को बताते हुए अन्य पदार्थों से भिन्न करता है। अच्छा, लक्षण का काम क्या है? लक्षण करता क्या है? हम लक्षण करते क्यों हैं? कि इसका लक्षण करो, ऐसा। लक्षण से किं कार्यं भवति? अन्य पदार्थात् भिन्न सत्ता स्थापनं, व्यावर्तनं इति एकेन पदेन वदामश्चेत् व्यावर्तनं। व्यावर्तयति, अन्यस्मात् भिन्नं करोति। हमने अगर जल का लक्षण बना दिया और उसको परीक्षण करके सिद्ध कर दिया, तो अब वो वायु से स्वयमेव जल पदार्थ भिन्न हो गए। वो भिन्न आपको समझ में आने लगेगा, वो तो भिन्न ही था, किंतु लक्षण जब आपने किया तब उसको भिन्न कैसे है ये आपने स्पष्ट रूप से परिभाषित कर दिया, है ना? तो व्यावर्तनं करोति लक्षणं। स्वरूपं बोधयति तदानीं भवति स्वरूपलक्षणं। तर्हि एकम् उदाहरणं मया दत्तं, सत्यं ज्ञानम् अनन्तं ब्रह्म इति। तटस्थलक्षणं कथं भवति? यत् सर्वस्मिन् काले भवति न वा इति आवश्यकं नास्ति। अविद्यमानं सत् व्यावर्तकत्वम्। अविद्यमानमस्ति चेदपि व्यावर्तयति, तादृशं भवति तटस्थलक्षणं। यथा तत्र सूत्रं वर्तते, जन्माद्यस्य यतः। ब्रह्मसूत्र में ये दूसरा सूत्र है, जन्माद्यस्य यतः। फिर शास्त्र योनित्वात् और तत्व समन्वय, और पहला तो है अथातो। तर्हि तत्र ब्रह्मपदं यदा सूत्रे आगतं तदानीं ब्रह्म इति किम् इति अग्रे सूच्यते। तत्र ब्रह्मणः लक्षणं क्रियते, तत्र स्वरूपलक्षणं, तटस्थलक्षणम् इति। तर्हि जगज्जन्मानि कारणानि, जगज्जन्म कारणं यद् वर्तते तद् ब्रह्म। अस्य जगतः जन्मनः यत् कारणं भवति तत् ब्रह्म इति। किन्तु कश्चन वदेत् प्रलयकाले तु तथा न भवति। प्रलयकाले जन्म न जायते, उत्पत्तिः न जायते, तदानीं तु प्रलयकालः। तर्हि किं तदा ब्रह्मणः ब्रह्मत्वं नास्ति वा? तर्हि उच्यते एतत् तटस्थलक्षणम्। अविद्यमानं सत्, प्रलय काल में तो जन्म नहीं हो रहा ना, उत्पत्ति नहीं हो रही, तो जो ये लक्षण किया कि जिससे ये पूरी सृष्टि उत्पन्न होती है वो ब्रह्म है, तो पूर्व पक्षी शंका करेगा ना कि प्रलय काल में तो नहीं हो रहा जन्म, तो फिर वो तो ब्रह्म नहीं है। तो कहा अरे नहीं भाई, ये तो तटस्थ लक्षण है,
स्वरूप लक्षण तो क्या है? सत्यम, ज्ञानम, अनंतम। वो तो प्रलय काल में भी वैसा ही नहीं। तथैव अन्येषु पदार्थेषु अपि भवति। परमाणुषु यत् स्वरूपं वयं लक्षणरूपेण वदामः तत् परमाणुषु न भवति, अथवा प्रलयकाले तत् सर्वं तत्त्वं तत्र न तिष्ठति, अतः तत् तटस्थलक्षणत्वेन उच्यते। प्रवृत्तिकाले तु तस्य तद् लक्षणं तत्र विद्यते, अतः तस्मिन् काले तद् लक्षणं तत्र घटते, किन्तु तस्य स्वरूपं यदस्ति तत्तु स्वरूपलक्षणं भवति। वयं बहु इतस्ततः इदानीं गतवन्तः, किन्तु एतत् बोधनीयमासीत्। किं स्वरूपलक्षणं, किं तटस्थलक्षणं। तटस्थलक्षणमेव उपलक्षणमपि कथ्यते। यथा कश्चन पृच्छति देवदत्तस्य गृहं कुत्र वर्तते, तर्हि केनापि कथ्यते काकवत् गृहं देवदत्तस्य। यत्र काकः उपविष्टः तद् गृहं देवदत्तस्य वर्तते। एतदपि तेन परिभाषितं, न लक्षणमेव दत्तं, किन्तु एतत् लक्षणं किं स्वरूपलक्षणं भवितुं शक्यते वा? सर्वदा काकः तत्रैव तिष्ठति वा? एवं तु न भवति। उड़ गया कौवा, उसकी इच्छा, लेकिन आपने वो लक्षण देके बताया। एवं स्यात् यस्मिन् काले सः जनः गतः तत्र काकः आसीत्, तर्हि तेन अवगतं। द्वितीयवारं गतवान् तदानीं काकः न आसीत् चेदपि तेन अवगतम्। एवं वयं प्रयोगं कुर्मः न वा? अवश्यं कुर्मः। सर्वदा तत्र तत् तत्त्वं नास्ति, अविद्यमानं सत् व्यावर्तयति इति भवति उपलक्षणम् अथवा तटस्थलक्षणं। तर्हि अत्र का चर्चा वर्तते? यत् उपलक्षणत्वेन अन्तर्भावः भवतु। उपलक्षणम् इतोपि वक्तुं शक्नुमः, उपलक्षणं यद् भवति तद् लक्ष्यम् अभिव्याप्य न तिष्ठति। उसका जो लक्ष्य है उसको वो पूरी तरह व्याप्त नहीं करता है, क्योंकि जैसे अभी एक उदाहरण दिया मैंने कि काक हर वक्त देवदत्त के घर पे बैठा नहीं रहता है। लक्ष्य क्या था? देवदत्त के घर को बताना, है ना। तो अभी वो कौवे को आपने सामने रख करके लक्षण किया, किंतु कौवा तो उड़ गया, है ना। तो वो सर्वदा उस लक्ष्य में रहेगा ये आवश्यक नहीं है ना। और पूरे लक्ष्य को वो अभिव्याप्त नहीं करता है, लेकिन उसमें कभी तो था वो कौवा। वैसे ही हम जो यहाँ बात कर रहे हैं कि जो भक्ति के भेद हैं, लक्षणा के भेद हैं, उसमें कहीं तो है ना ध्वनि। तो ये उपलक्षण के रूप में स्वीकार कर लो, अलग से मत कहो, दो ही कहो। अभिधा लक्षण, लक्षणा के एक भेद में ध्वनि भी है, ऐसा मान लो, है ना। तो उपलक्षणत्वेन इसको आप स्वीकार कर लो, ठीक है ना। बात समझ में आ रही है? एकम इतोपि उदाहरणं भवन्तः जानन्ति कदाचित्। केनापि उच्यते माता वर्तते, बालम् उक्त्वा गच्छति, अत्र दधि स्थापितं, काकेभ्यो दधि रक्षताम्। कोई कौवा आकर के दही को न खा ले, उसकी रक्षा करना। तर्हि बालः किं करोति? विडालः कश्चन आगतः चेत् तत्र रक्षणं करोति न वा? समझे हो तुम? क्या नाम है तुम्हारा? हितेश। हितेश यहीं पढ़ते हो? हाँ, पाणिनि में पढ़ते हो, शास्त्री में। हाँ, अभी बताओ, तुमको मैंने बोला कि नीतेश ये यहाँ पे दही पड़ा है, इसकी कौवे से रक्षा करना। तो अभी बिल्ली आ गई, तो तुम उसको बचाओगे कि दही को बचाओगे? किमर्थम एवं भवान कृतवान? भवान उपलक्षणत्वेन अंगीकृतवान्। इत्युक्ते ज्ञातवान् यत् येऽपि दध्युपघातकाः जीवाः पदार्थाः वा भवन्ति, तेभ्यः सर्वेभ्यः दधि रक्षणीयम् इति अनेन ज्ञातम्। कस्मात् ज्ञातम्? उपलक्षणत्वेन अयं ज्ञातवान्। ये केऽपि तत्र हानिं कुर्वन्ति, दधि नाशयन्ति, तेभ्यः सर्वेभ्यः तत्र रक्षा कर्तव्या। तर्हि एवं भवति चेत् अत्रापि तथैव कुर्वन्तु। भक्तेः बहवः भेदाः सन्ति, तत्र क्वचित् एकत्र ध्वनेः अपि अन्तर्भावं कुर्वन्तु, तेनैव ध्वनेः ज्ञानं भविष्यति। जैसे एक कौवे के कहने से आपको बाकी सब विनाशक जीवों का बोध हो गया, वैसे ही किसी एक भेद में इसके चले जाने से ध्वनि पदार्थ का बोध हो जाएगा। समझ रहे हो ना? पहले शंका समझो,
तो फिर हम समाधान करेंगे। ठीक है, 3 शंकाएं हुई। पहली शंका क्या? हाँ, कुछ लोग ऐसा भी तो करते हैं, जैसे हाँ। होता है उदाहरण की घोड़े को पानी दिखा लाओ, हाँ। तो वो केवल दिखा कर ही दिखा के लौटाते ना। हैं, तो फिर उनके लिए क्या करें? अतएव उच्यते दिल्ली को छोड़ देगा। हाँ, अतएव उच्यते सर्वदयाः के भवन्ति तेन स न जानाति सः अतएव गौरवाहिकः इति उदाहरणं दत्तमस्ति न। सः तस्य जाड्यमस्ति, मान्द्यमस्ति, तर्हि स केवलं दर्शयित्वा एव आनयति। एवं भवति बहुषु स्थलेषु। एवं यदा परिवेषणं भवति, यदा सर्वे भोजनार्थम् उपविशन्ति, केचन परिवेषयन्ति। परिवेषणं नाम परोसनं। तर्हि बहुत्र उच्यते, यथा अस्माकं क्षेत्रे अपि एवम् उच्यते, एक बार जाओ रोटी दिखा ले आओ, एक बार पूरी दिखा ले आओ। तो दिखा ले आओ इत्युक्तौ सः न परिवेषयति, केवलं तत्र दर्शनं कारयति, आनयति, अनन्तरम् अन्तः आगत्य वदति दर्शितम् इति। जैसे ट्रेन में बोलते हैं चाय बोलो चाय बोलो। हाँ, तर्हि सर्वे यदि वदन्ति, तर्हि पश्यतु, लक्षणायाः प्रयोगं प्रतिपदं वयं कुर्मः, किन्तु तत्र तथा किमपि चारुत्वं न भवति। यत् उत्कर्षातिशयः यः अपेक्षते तादृशः न भवति। अतः तत्र व्यञ्जना तु नास्ति, नो चेत् व्यञ्जनायाः माहात्म्यमेव न्यूनं भवति, लक्षणा तु बहुषु स्थलेषु भवति। वयं सम्पूर्णदिने एतत् प्रयोगं कुर्मः। यथा भवान् उक्तवान्, यदि चाय बोलो इति सर्वेपि चाय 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 इति कुर्वन्ति चेत् सः यः चालकः अस्ति यानस्य, सः एव यानम् इदानीम् अग्रे न चालयिष्यति, सः चिन्तयिष्यति किं जातमस्ति अत्र। तर्हि ईदृशानि उदाहरणानि स्वजीवने भवन्तः प्रतिदिनं पश्यन्ति। तर्हि अत्र किं, जो 3 पर्याय बोले, 3 बातें कही कि या तो ध्वनि और भक्ति पर्याय मान लो। हाँ, पर्याय जैसे हम घड़े के लिए कलश शब्द का प्रयोग कर लेते हैं, है ना, जल के लिए नीर वारी इनका प्रयोग कर लेते हैं, ऐसे पर्याय मान लो। तो पर्याय कब होता है? जब स्वरूप में कोई भेद ना हो। तो अभी आनंदवर्धन क्या सिद्ध करेंगे? स्वरूप में ही भेद, है ना। ये सामान्य रूप से जानते, फिर उनकी भाषा में जानते हैं कि स्वरूप में ही भेद है। जो भक्ति है वो ध्वनि नहीं है। ठीक है, फिर दूसरा क्या है? दूसरा कहते हैं कि लक्षण मान लो, मतलब जो भक्ति है वही ध्वनि का लक्षण है। जैसे पृथ्वी का लक्षण है पृथ्वीत्व, यदि लक्षण हो गया तो फिर क्या होगा? वहां पे क्या देखते हैं हम? व्याप्ति। जहां जहां पृथ्वीत्व है वहां पृथ्वी होगी, है ना। तो ऐसी स्थिति है क्या कि जहां जहां भक्तित्व है वहां वहां आपको ध्वनित्व देखना दिख रहा है, ऐसा है क्या? तभी हम कह सकते हैं ये इसका लक्षण है ना। तो उसको खंडन करेंगे कि ऐसा नहीं है। देखो यहाँ यहाँ लक्षणा तो है, लेकिन यहाँ व्यंजना का कोई दर्शन ही नहीं हो रहा, तो कैसे आप लक्षण कह सकते हो? जबकि लक्षण अगर कर रहे हैं तो क्या ऐसा होता है कि पृथ्वीत्व के बिना भी पृथ्वी हो, जलत्व के बिना भी जल हो, मनुष्यत्व के बिना भी मनुष्य हो? ऐसा नहीं होता। यह उदाहरणं किमपि तथा आसीत्। हास्यपरिहासाय वयं वदामः अत्र मानवता नास्ति, एवं नास्ति, किन्तु एवं तत्त्वतः तु न सम्भवति। तत्र तु लक्षणत्वेन वर्तते, तत् समवायेन तिष्ठति एव, तत्र भिन्नं वयं कर्तुं न प्रभवामः। पुनः उपलक्षणं किम् इत्यपि अस्माभिः ज्ञातं। तो उपलक्षण के रूप में आप ले सकते हैं क्या? तो जो पूर्व पक्षी अर्थात भक्तवादी वो कहते हैं कि चलो लक्षण नहीं हो रहा तो उपलक्षण मान लो, तो कहेंगे नहीं उपलक्षण भी नहीं होता, वहां पर भी दोष उपस्थित हो जाएंगे। तो कैसे कैसे दोष उपस्थित हो रहे हैं वो अब आनंदवर्धन बताएंगे। तो ये शंका थी। इन तीनों का क्रमशः खंडन करेंगे, उसके बाद में देखते हैं आगे क्या क्या और कहते हैं। तो अग्रे पश्यामः अत्र किम् उक्तम् यद्यपि उक्तं यदप्युक्तं भक्तिर्ध्वनिरिति तत् प्रतिसमाधीयते, तस्य निराकरणं कुर्वन्ति, समाधानं प्रस्तौति आनन्दवर्धनः। आदौ यत् प्रथमा शंका वर्तते भक्तिः ध्वनेः पर्यायः, तर्हि अत्र उच्यते भक्त्या बिभर्ति नैकत्वं रूपभेदादयं ध्वनिः अयम् उक्तप्रकारो ध्वनिर्भक्त्या नैकत्वं बिभर्ति भिन्न रूपत्वात्, एकत्वं न बिभर्ति। भक्ति और ध्वनि इन दोनों का एकत्व नहीं हो सकता। किमर्थम् इति चेत् भिन्न रूपत्वात्, द्वयोः रूपमेव भिन्नं वर्तते। किमर्थं भिन्नं? तर्हि अग्रे सूच्यते वाच्य व्यतिरिक्तस्यार्थस्य वाच्यवाचकाभ्यां
तात्पर्येण प्रकाशनं यत्र व्यङ्ग्य प्राधान्ये सध्वनि आदौ उक्तं ध्वनि कुत्र भवति किमुच्यते वाच्य व्यतिरिक्तस्यार्थस्य वाच्यार्थः न तदतिरिक्तः यः अर्थः भवति इत्युक्तौ व्यङ्ग्यार्थः तत्रापि विशेषः कश्चन तात्पर्यः भवति यः वक्ता वर्तते अथवा श्रोता वर्तते यः कविः वर्तते तस्य तत्र कश्चन विशिष्टः तात्पर्यः वर्तते अतः तेन तात्पर्यविशेषेण व्यञ्जनया वृत्त्या यत्र वाच्यातिरिक्तः अर्थः प्रकाश्यते सः भवति ध्वनिः किन्तु भक्तिः तु तादृशी न भवति तत्र तु किं भवति उपचारमात्रं तत्र केवलम् उपचारमात्रं भवति अभी उपचार क्या है उसका अर्थ हमने समझा आ गए थे तुम तब तक नहीं आए थे ठीक है तो अभी जब खाने के लिए जाएंगे ना तब उसी समय उपचार क्या होता है वो ये लोग जाएंगे फिर मैं बताऊंगी नहीं तो फिर हम वापस पीछे चले जाएंगे तो अभी क्या कहा उपचारमात्रं तु भक्तिः केवलम् उपचारमात्रं भवति ततः अधिकं किमपि तत्र न भवति उपचारः सामान्यरूपेण यत्र द्वयोः भिन्नयोः पदार्थयोः अपि भेदप्रतीतेः स्थगनं भवति तत्र आरोपः भवति अतः भक्तौ केवलम् एतदेव भवति ततः अग्रे किमपि तत्र न चिन्तनीयम् उक्तमेव मुख्यार्थबाधः भवति मुख्यार्थयोगः भवति तत्र रूढिवशात् प्रायः अन्यः अर्थः लक्ष्यते यत्र प्रयोजनं भवति तस्मिन् विषये चर्चा क्रियते यत्र प्रयोजनं भवति तत्र व्यञ्जना अपेक्षते तर्हि व्यञ्जनायाः एव माहात्म्यम् अधिकं वर्तते लक्षणायाः अपि पूर्णप्रतिपादनाय एकस्मिन् स्थले व्यञ्जना अपेक्षते किन्तु व्यञ्जनायाः कृते अस्याः अपेक्षा मुख्यार्थबाधस्य अपेक्षा सर्वदा अस्ति इति नास्ति अतः स्वरूपतः एव द्वयोः भेदः दृश्यते दोनों में स्वरूपतः भिन्नता है अच्छा ध्वनि का क्या तात्पर्य होता है ध्वनि शब्द ध्वनि से किस किस का ग्रहण होता है प्रथम कक्षायां भवद्भिः ज्ञातं न वा तदपि ज्ञातव्यम् अधुना मया चिन्तितं ध्वनिः इति पदेन कस्य कस्य ग्रहणं भवति ध्वनिभेदान् न वदति ध्वनिः इति वारं वारम् अस्माभिः उच्यते तर्हि अनेन कस्य ग्रहणं कुर्मः व्यञ्जनया यत् अर्थस्य बोधः भवति तद् अर्थस्य ध्वनि इति पदेन अर्थः प्रायः ग्रहणं एकः इतोपि अस्ति परिभाषां भवती वदति अस्तु अहं सूचयामि जलं पातव्यमासीत् प्रश्नं कृतवती ध्वनिः इति भवन्तः वदन्ति अनेन पञ्चार्थाः ग्रह्याः तर्हि वनति वनयति यः व्यङ्ग्यः अर्थः एतदवश्यं स्मरन्तु पुनः ध्वनति ध्वनयति यः व्यञ्जकः शब्दः सध्वनि इतोपि ध्वन्यते अनेन व्यापारेण सः व्यञ्जना व्यापारः ध्वनिः इतोपि ध्वन्यते अस्मिन् तत् काव्यं ध्वनिः ध्वन्यते रस वस्तु अलंकारश्च
एते ध्वनिपदेन तर्हि ध्वनिपदेन एतेषामपि व्यवहारः यः शब्दः ध्वनयति सः शब्दः अपि ध्वनि यः अर्थः ध्वन्यते सः अर्थः अपि ध्वनि पुनः ये रसादयः रसध्वनि वस्तुध्वनि अलङ्कारध्वनि इति वयं वदामः तर्हि एतेषामपि ध्वनिपदेन व्यवहारः पुनः यया वृत्त्या येन व्यापारेण ध्वन्यते सः व्यञ्जनव्यापारः अपि ध्वनिः पुनः यस्मिन् काव्ये एते समाविशन्ति तत् काव्यमपि ध्वनि वयं वदामः न एतत् उत्तमकाव्यस्य उदाहरणं एतत् काव्यमपि ध्वनिकाव्यम् इति व्यवहारः एतत् भवद्भिः ज्ञातव्यं ध्वनिपदस्य एते पञ्च अर्थाः भवन्ति मध्ये मध्ये एवं वयं वारं वारं प्रश्ने गच्छामः किन्तु एतत् सर्वं महत्त्वपूर्णमस्ति एतद् यदि स्पष्टतया जानन्ति चेत् अग्रे प्रश्नः न उदेति नो चेत् यत्र भवन्तः स्वयं चिन्तयिष्यन्ति अत्र तु शब्दविषये उक्तम् अत्र अर्थविषये उच्यते अत्र तु व्यञ्जनव्यापारस्य कृते अपि ध्वनिशब्दस्य प्रयोगः पुनश्च काव्ये काव्यम् इत्यपि ध्वनिकाव्यम् इति वयं वदामः तर्हि एतेषां पञ्चानामपि ज्ञानं तत्र भवति है ना हम जो बोलते हैं ना ध्वनि ध्वनि शब्द से ये 5 अर्थ आपको जानने हैं जिस शब्द से वो अर्थ आ रहा है प्रतीयमान अर्थ उसे भी आपको ध्वनि कहना है उसका भी ध्वनि पद से व्यवहार होता है जो अर्थ प्रकट हो रहा है उसका भी ध्वनि पद से व्यवहार होता है जो वस्तु रस और अलंकार ये 3 ध्वनि के भेद कहे हैं तो उनका भी ग्रहण ध्वनि शब्द से होता है जिस काव्य में ये सभी दिखाई दे रहे हैं उस काव्य को भी ध्वनि काव्य ऐसा कहते हैं और एक और क्या बचा जिस व्यापार के द्वारा सबसे महत्वपूर्ण तो वही तो उसको व्यंजना व्यापार को भी ध्वनि कहते हैं ठीक है एते पंच हाँ अग्रे पुनः अत्र आगच्छामः किमुक्तम् एतत् भवद्भिः ज्ञातम् उपचारमात्रं तु भक्तिः किन्तु यत् ध्वनितत्त्वं वर्तते तत्तु भिन्नमेव तत्र वाच्यातिरिक्तः कश्चन चमत्कारपूर्णः अर्थः तात्पर्यविशेषेण प्रकाश्यते ध्वन्यते तत्र भवति ध्वनिव्यवहारः किन्तु भक्तौ तु तथा न भवति अतः स्वरूपतः भेदवशात् ध्वनिः भक्तेः पर्यायः न इति प्रथमशङ्कायाः उत्तरम् एतावदेव दत्तम् अवश्यं ये पहली जो शंका थी ना इसका उत्तर आनंदवर्धन ने दे दिया कि स्वरूपतः ही दोनों भिन्न है भक्ति में केवल उपचार होता है और ध्वनि में तो कोई अत्यंत चमत्कारपूर्ण अपूर्व प्रतीयमान जो अर्थ है आगे बताएंगे कि वो और किसी भी प्रकार से व्यक्त नहीं किया जा सकता था है ना हमारे पास कोई और मार्ग नहीं था वही यही उत्तम मार्ग ही उसका आश्रय था उतना सुंदर अर्थ तभी आ सकता था जब हम इस ध्वनि मार्ग का अनुसरण करें तो ऐसा जो चमत्कार है वो ध्वनि में ध्वनि के द्वारा प्रकट होता है वहाँ हम ध्वनि है ऐसा व्यवहार करते हैं लेकिन भक्ति में तो केवल उपचार है वही खत्म हो जाता है उसका है ना उसमें उसका ऐसा आनंद नहीं है जैसे व्यंजना का आनंद है तो स्वरूपतः ही दोनों भिन्न है इसीलिए हम इन दोनों को पर्याय नहीं करेंगे ठीक है अब आगे चल रहे हैं सर्वाधिकम अत्रैव वक्तव्यम् अस्ति अतः अग्रे इदानीं चलामः एतावत् ज्ञातम् अतुल समझे हो ठीक है अग्रे पश्यतु उक्तं मा चैतस्यात् भक्तिर्लक्षणं ध्वनेः इत्याह एतद् भक्तिर्लक्षणमपि न स्यात् किमर्थं न स्यात् इति चेत् अतिव्याप्तेरथा व्याप्तिर्न चासौ लक्ष्यते तया अत्र दोषद्वयं तेन उक्तं यदि भक्तिः ध्वनेः लक्षणमिति उच्यते चेत् तत्र अतिव्याप्तिदोषः अपि आपतति अव्याप्तिदोषः अपि आपतति किमर्थम् इति अग्रे सम्यक विवेचनं करोति नैव भक्त्या ध्वनिर्लक्ष्यते भक्ति के द्वारा ध्वनि लक्षित नहीं हो सकती क्यों नहीं हो सकती अतिव्याप्तेः अव्याप्तेश्च तत्र दोषद्वयं भविष्यति इति तत्र अतिव्याप्तिर्ध्वनिर्व्यतिरिक्तेऽपि विषयेः भक्तेः सम्भवात् अतिव्याप्तिदोषः कदा भवति माधुरी सूचयतु अतिव्याप्तिदोष कब होता है
अलक्ष्ये वर्तनम् अतिव्याप्तिः। अलक्ष्ये वर्तनम् इति अतिव्याप्तिः इत्युक्तौ लक्ष्यातिरिक्तस्थले अपि लक्षणं दृश्यते। यद् अस्माकं लक्ष्यं नास्ति तत्रापि यदि लक्षणं प्रविशति चेत् तत्र किं वदामः? अतिव्याप्तिदोषः। किम् उदाहरणं दृष्टमासीत् अस्माभिः? हाँ, सींग और भी जगह दिखते हैं ना, तो फिर गाय का लक्षण अगर आपने श्रृंगित्व किया है तो वो सही है क्या? नहीं है ना। वो कैसे हो जाएगा? वो अतिव्याप्ति दोष से ग्रस्त हो जाएगा, है ना। क्यों? क्योंकि जो श्रृंग है वो तो गाय से अतिरिक्त भी बहुत सारे पशुओं में दिखाई दे रहे हैं। तो वैसे ही अभी यहाँ बताएंगे कि अगर हम भक्ति को ध्वनि का लक्षण बनाएंगे तो अतिव्याप्ति दोष हो जाएगा। अर्थात जहाँ जहाँ हमें लक्षणा मिल रही है वहाँ व्यंजना तो है ही नहीं, है ना, लेकिन फिर भी अगर आप ऐसा लक्षण कर दोगे तो वहाँ पे वो व्याप्त होने लगेगा, जबकि वहाँ पे व्यंजना है ही नहीं, ध्वनि है ही नहीं। फिर भी आप कह रहे हो कि लक्षण है तो फिर वहाँ ध्वनि को दिखना चाहिए, पर वैसा नहीं होगा, है ना। तो देखिए उदाहरण देते हैं। यत्र हि व्यंग्यकृतं महत् सौष्ठवं नास्ति तत्रापि उपचरित शब्दवृत्त्या प्रसिद्ध्यनुरोध प्रवर्तित व्यवहाराः कवयो दृश्यन्ते। किमुक्तं? यत्र येषु काव्येषु व्यंग्यस्य किमपि चमत्कारः न दृश्यते, महत् सौष्ठवं न दृश्यते, व्यंग्य का कोई चमत्कार नहीं है, कोई सौष्ठव नहीं है, फिर भी वहाँ पर जो है कवियों ने जिस प्रकार के प्रयोग किए हैं उपचार वृत्ति से वो तो दिखाई देते हैं। जैसे कि एक एक उदाहरण दे रहे हैं। पहला उदाहरण, परिम्लानं पीनस्तन जघन संघाद उभयतस्तनोर्मध्यस्यान्तः परिमीलनं प्राप्य हरितम् इदं व्यस्तन्यासं श्रद्धभुजलता क्षेमवलनैः विषाङ्ग्याः सन्तापं वदति पत्रशयनम्। भवतां कृते अपि अवकाशः अपेक्षते न? तर्हि एतत् किञ्चित् अस्य स्थगनं भवति। स्थगनं करोतु अस्य। तर्हि भवन्तः चायं पीत्वा आगच्छन्तु।